श्री गणेशाय नमः। ओम श्री परमात्मने नमः। श्री राधा कृष्णाभ्यां नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते महापुराणे दशमस्कन्धे पूर्वार्धे अथ षष्ठोऽध्यायः। श्री शुक उवाच। नन्दः पथिवचः शौरैर्नमृषेति विचिन्तयन् हरिं जगाम शरणम् उत्पातागमशङ्कितः। कंसेन प्रहिता घोरा पूतना बालघातिनी। शिशूंश्चचार निघ्नन्ति पुरग्रामव्रजादिषु। न यत्र श्रवणादीनि रक्षोघ्नानि स्वकर्मसु। कुर्वन्ति सात्वतां भर्तुर्यातु धान्यश्च तत्र हि। साखेचर्ये कदोपेत्य पुतनानन्दगोकुलम्। योषित्वा माययात्मानं प्राविशत् कामचारिणी। तां केशबन्धव्यतिशक्तमल्लिकां बृहन्नितम्बस्तनकृच्छ्रमध्यमाम्। सुवाससङ्कम्पितकर्णभूषणत्विषोल्लसत्कुन्तलमण्डिताननाम्। वल्गुस्मितापाङ्गविसर्गवीक्षितैर्मनोहरन्तीं वनितां व्रजौकसाम्। अमंसताम्भोजकरेण रूपिणीं गोप्य श्रियं द्रष्टुमिवागतां पतिम्। बालगृहस्तत्र विचिन्वति शिशून् यद्रच्छयानन्दगृहे सदन्तकम्। बालं प्रतिच्छन्न निजोरुतेजसं ददर्श तल्पेऽग्निमिवाहितं भसि। विबुध्यतां बालकमारिकाग्रहं चराचरात्मा सनिमीलिते क्षणः। अनन्तमारोपयदङ्कमन्तकं यथोरगं सुप्तमबुद्धिरज्जुधिः। तां तीक्ष्णचित्तामतिवामचेष्टितां वीक्ष्यान्तराकोशपरिच्छदासिवत्। वरस्त्रियं तत्प्रभया च धर्षिते
निरीक्षमाणे जननी यतिष्ठताम् तस्मिन् स्तनं दूर्जरवीर्यमुल्बणम् घोराङ्कमादाय शिशोर्ददावथ गाढं कराभ्यां भगवान् प्रपीड्यत प्राणैः समङ्रोषसमन्वितोऽपिबत् सा मुञ्चालमिति प्रभाषिणी निष्पीड्यमानाखिलजीवमर्मणि विवृत्य नेत्रे चरणौ भुजौ मुहुः प्रस्विन्नगात्रा क्षिपतिरुरोदः तस्याः स्वनेनातिगभीररंहसा साद्रीर्महीद्यौश्च चचालसग्रहा रसादिशश्च प्रतिनेदिरे जना पेतुक्षितौ वज्रनिपातशङ्कया निशाचरित्थं व्यथितस्तनव्यसूर्व्यादाय केशांश्चरणौ भुजावपि प्रसार्य गोष्ठे निजरूपमास्थिता वज्राहतो वृत्र इवापतन्नृप पतमानोऽपि तद्देहस्त्रिगव्युत्यन्तरद्रुमान् चूर्णयामास राजेन्द्र महदासीत्तदद्भुतम् ईशामात्रोग्रद्रष्टास्य गिरिकन्दरनासिकं गण्डशैलस्तनं रौद्रं प्रकीर्णारुणमूर्धजम् अन्धकूपगभीराक्षं पुलिनारोहभीषणं बद्धसेतुभुजार्वङ्घ्रिशून्यतो यहृदोदरं सन्तत्र सुस्म तद्वीक्ष्य गोपा गोप्यः कलेवरं पूर्वं तु तन्निस्वनितभिन्नहृत्कर्णमस्तकाः बालं च तस्या उरसि क्रीडन्तमकुतो भयं गोप्यस्तूर्णं समभ्येत्य जगृहुर्जातसम्भ्रमाः यशोदारोहिणीभ्यां ताः समं बालस्य सर्वतः रक्षां विदधिरे सम्यग् गोपुच्छभ्रमणादिभिः गोमूत्रेण स्नापयित्वा पुनर्गोरजसार्भकं रक्षां चक्रुश्च शक्रुता द्वादशाङ्गेषु नामभिः गोप्यः संस्पृष्टसलिला अङ्गेषु करयोः पृथक् न्यस्यात्मन्यथ बालस्य बिजन्या समकुर्वत अव्यादजोऽङ्घ्रिमणिमांस्तव जान्वथोरु यज्ञोच्युतः कटितटं जठरं हयास्यः हृत्केशवस्त्वदुर ईश इनस्तु कण्ठं विष्णोर्भुजं मुखमुरुक्रम ईश्वरः कम् चक्र्यग्रतः सह गदो हरिरस्तु पश्चात् त्वत्पार्श्वयोर्धनुरसि मधुहाजनश्च कोणेषु शङ्ख उरुगाय उपर्युपेन्द्रस्तार्क्ष्यः क्षितौ हलधरः पुरुषः समन्तात् इन्द्रियाणि हृषीकेशः प्राणान्नारायणोऽवतु श्वेतद्वीपपतिश्चित्तं मनो योगेश्वरोऽवतु वृष्णिगर्भस्तु ते बुद्धिमात्मानं भगवान् परः क्रीडन्तं पातु गोविन्दः शयानं पातु माधवः व्रजन्तमव्याद्वैकुण्ठ आसीनं त्वां श्रियः पति भुञ्जानं यज्ञभुक् पातु सर्वग्रहभयङ्करः डाकिन्यो यातु धान्यश्च कुष्माण्डायैर्भकग्रहाः भूतप्रेतपिशाचाश्च यक्षरक्षो विनायकाः कोटरा रेवती ज्येष्ठा पुतना मातृकादयः उन्मादाये ह्यपस्मारा देहप्राणेन्द्रियद्रुह
स्वप्नद्रष्टा महोत्पाता वृद्धबालग्रहाश्च ये सर्वे नश्यन्तु ते विष्णोर्नामग्रहणभीरवः। श्रीशुक उवाच इति प्रणयबद्धाभिर्गोपीभिः कृतरक्षणं पाययित्वा स्तनं माता सन्न्यवेशयदात्मजं तावन्नन्दादयो गोपा मथुराया व्रजङ्गताः विलोक्य पुतना देहं बभूवुरतिविस्मिताः। नूनं बतर्षिः सञ्जातो योगेशो वा समाससः स एव द्रष्टो ह्युत्पातो यदाह न कदुन्दुभिः कलेवरं परशुभिश्छित्त्वा तत्ते व्रजौकसः दूरे क्षिप्त्वा वयवशोऽन्यदहन् काष्ठधिष्ठितं दह्यमानस्य देहस्य धूमश्चा गुरुसौरभः। उत्थितः कृष्णनिर्भुक्तः सपद्या हतपाप्मनः पूतना लोकबालग्नि राक्षसी रुधिराशना जिघांसयापि हरये स्तनं दत्त्वापसद्गतिं किं पुनः श्रद्धया भक्त्या कृष्णाय परमात्मने यच्छन् प्रियतमं किं नु रक्तास्तन्मातरो यथा पद्भ्यां भक्तहृदिस्थाभ्यां वन्द्याभ्यां लोकवन्दितैः अङ्गं यस्याः समाक्रम्य भगवानपि बत्स्तनं यातु धान्यपि सा स्वर्गमवाप जननी गतिं कृष्णभुक्तस्तनक्षीरा किमु गावो नु मातरः पयांसि यासामपि बत्पुत्रस्नेहस्नुतान्यलं भगवान् देवकीपुत्रः कैवल्याद्यखिलप्रदः तासामविरतं कृष्णे कुर्वतीनां सुतेक्षणं न पुनः कल्पते राजन् संसारो ज्ञानसम्भवः कटधूमस्य सौरभ्यमवग्राय व्रजौकस किमिदं कुत एवेति वदन्तो व्रजमाययोः ते तत्र वर्णितं गोपः पुतनागमनादिकं श्रुत्वा तन्निधनं स्वस्ति शिशोश्चासन् सुविस्मिताः। नन्दः स्वपुत्रमादाय प्रीत्यागतमुदारधीः मूर्ध्न्युपाघ्राय परमां मुदं लेभे कुरुद्वः य एतत्पूतना मोक्षं कृष्णस्यार्भकमद्भुतं शृणुयात् श्रद्धया मर्त्यो गोविन्दे लभते रतिम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे षष्ठोऽध्यायः। श्रीराधाकृष्णाभ्यां नमः। ॐ श्री परमात्मने नमः। ॐ नमो भगवते वासुदेवाय।